सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सुगन्धमयता। शबरीं द्रष्टुं तस्याः आश्रमं प्रति आगच्छत् श्रीरामः। आश्रमं परितः बहवः वृक्षाः लताः च आसन्। ते सर्वे वृक्षलतादयः पुष्पैः पूर्णाः आसन्। तानि पुष्पाणि वर्णैः शोभमानानि सुगन्धपूर्णानि च आसन्। एकम् अपि पुष्पं म्लानं शुष्कं वा न दृश्यते स्म। दर्शनमात्रेण वनं मनः हरति स्म। तत् वनं दृष्ट्वा सन्तुष्टान्तरङ्गः रामः शबरीम् अपृच्छत्, आर्ये, एतत् वनं नितरां विशिष्टं दृश्यते। वने एकमपि पुष्पं म्लानं शुष्कं वा नास्ति, कथम् एतत् इति। तदा शबरी अवदत्, सा च काचित् कथा। पूर्वम् एतस्मिन् आश्रमपरिसरे मातङ्गः नाम महर्षिः निवसति स्म। आश्रमे बहवः विद्यार्थिनः अपि निवसन्ति स्म। महर्षिः आसीत् नितरां वृद्धः। कदाचित् चातुर्मास्यकालः उपस्थितः। आश्रमे काष्ठसङ्ग्रहः समाप्तप्रायः आसीत्। महर्षिः अचिन्तयत् यत् वृष्टेः आरम्भतः पूर्वं यदि काष्ठानि न सङ्गृह्येरन् तर्हि वृक्षाकाले महत् कष्टम् अनुभोक्तव्यं भवेत् इति। शिष्येषु केनापि एतद्विषये अवधानं दत्तं न आसीत्। अतः एकदा प्रातःकाले वृद्धः महर्षिः एव परशुं गृहीत्वा काष्ठसङ्ग्रहाय आश्रमात् निर्गतवान्। एतद् दृष्ट्वा स्वस्य अनवधानतायाः विषये लज्जाम् अनुभवन्तः आश्रमवासिनः शिष्याः स्वयमपि परशुं गृहीत्वा आचार्यम् अनुसृतवन्तः। सायङ्कालपर्यन्तं तैः काष्ठसङ्ग्रहः कृतः। सायं सङ्गृहीतानि काष्ठानि सर्वाणि आश्रमम् आगतानि। सूर्यास्तसमये सर्वे नितरां स्विन्नाः सन्तः आश्रमं प्रत्यागतवन्तः। तेषां शरीरतः स्वेदबिन्दवः पतन्ति स्म। यत्र यत्र स्वेदबिन्दवः अपतन् तत्र सर्वत्र सुन्दराणि पुष्पाणि दृष्टानि। गच्छता कालेन तानि एव आश्रमपरिसरे लतारूपेण सस्यरूपेण च प्रसृतानि। तस्मात् आश्रमे सर्वत्र वृक्षेषु लतासु च पुष्पाणि दृश्यन्ते। स्वेदात् उत्पन्नानाम् एतेषां पुष्पाणां म्लानता शुष्कता वा नास्ति। अतः एव एषः आश्रमपरिसरः सर्वदा सुगन्धमयः भवति इति। सत्यं खलु वाचकाः श्रमपूर्णानि कार्याणि सदा सुगन्धप्रसारकाणि भवन्ति। श्रमजीविनः स्वेदधारा लोकस्य पोषिका भवति। तस्याः कारणतः एव जनानां जीवनम् अपि सुगन्धमयं भवति।